अथ एकोनचत्वारिंशः सर्गः। ते प्रयाता महात्मानः पार्थिवास्ते प्रहृष्टवत् गजवाजिसहस्रौघैः कम्पयन्तो वसुन्धराम्। अक्षौहिण्यौ हि तत्रासन् राघवार्थे समुद्यताः भरतस्याज्ञयानेकाः प्रहृष्टबलवाहनाः। ऊचुस्ते च महीपाला बलदर्पसमन्विताः न राम रावणं युद्धे पश्यामः पुरतः स्थितम्। भरतेन भयं पश्चात् समानीता निरर्थकम् हता हि राक्षसाः क्षिप्रम् पार्थिवैः स्युर्न संशयः। रामस्य बाहुवीर्येण रक्षिता लक्ष्मणस्य च सुखं पारे समुद्रस्य युद्धेमभिगतज्वराः। एताश्चान्याश्च राजानः कथास्तत्र सहस्रशः कथयन्तः स्वराज्यानि जग्मुर्हर्षसमन्विताः। स्वानि राज्यानि मुख्यानि रिद्धानि मुदितानि च समृद्धधनधान्यानि पूर्णानि वसुमन्ति च। यथा पुराणि ते गत्वा रत्नानि विविधान्यथ रामस्य प्रियकामार्थमुपहारं नृपा ददुः। अश्वान्यानानि रत्नानि हस्तिनश्च मदोत्कटान् चन्दनानि च मुख्यानि दिव्यान्याभरणानि च। मणिमुक्ता प्रवालांस्तु दास्यो रूपसमन्विताः अजाविकं च विविधं रथांस्तु विविधान् बहून्। भरतो लक्ष्मणश्चैव शत्रुघ्नश्च महाबलः आदाय तानि रत्नानि स्वां पुरीं पुनरागताः। आगम्य च पुरीं रम्या मयोध्यां पुरुषर्षवाः तानि रत्नानि चित्राणि रामाय समुपानयन्। प्रतिगृह्य च तत्सर्वं रामः प्रीतिसमन्वितः सुग्रीवाय ददौ राज्ञे महात्मा कृतकर्मणे। विभीषणाय च ददौ तथान्येभ्योऽपि राघव राक्षसेभ्यः कपिभ्यश्च यैर्वृतो जयमाप्तवान्। ते सर्वे रामदत्तानि रत्नानि कपिराक्षसाः शिरोभिर्धारयामासुर्भुजेषु च महाबलाः। हनूमन्तं च नृपति इक्ष्वाकूणां महारथः अंगदं च महाबाहु मङ्कमारोप्य वीर्यवान्। रामः कमलपत्राक्षः सुग्रीवमिदमब्रवीत् अंगदस्ते सुपुत्रोऽयं मन्त्री चाप्यनिलात्मजः। सुग्रीवमन्त्रिते युक्तौ मम चापि हिते रतौ अर्हतो विविधां पूजां त्वत्कृते वै हरीश्वर। इत्युक्त्वाप्यपमुञ्चाङ्गात् भूषणानि महायशाः सौबबन्ध महार्हाणि तदाङ्गद हनूमतोः। आभाष्य च महावीर्यान् राघवो यूथ पर्षवान्। नीलं नलं केसरिणं कुमुदं गन्धमादनं सुषेणं पनसं वीरं मैन्दं द्विविधमेव च जाम्बवन्तं गवाक्षं च विनतं धूम्रमेव च। बलीमुखं प्रजङ्घं च
सन्नादं च महाबलं दरीमुखं दधिमुखो मिन्द्रजानुं च यूथपम् मधुरं श्लक्ष्णया वाचा नेत्राभ्यामापि वह्निव सुहृदो मे भवन्तश्च शरीरं भ्रातरस्तथा युष्माभिरुद्धृतश्चाहं व्यसनात् काननौकसः धन्यो राजा च सुग्रीवो भवद्भिः सुहृदाम्बरैः एवमुक्त्वा ददौ तेभ्यो भूषणानि यथार्हतः वज्राणि च महार्हाणि सस्वजे च नरर्षभः ते पिबन्तः सुगन्धीनि मधूनि मधुपिङ्गलाः मांसानि च सुमृष्टानि मूलानि च फलानि च एवं तेषां निवसतां मासः साग्रो ययौ तदा मुहूर्तमिव ते सर्वे रामभक्त्या च मेनिरे रामोऽपि रेमे तैः सार्धं वानरैः कामरूपिभिः राक्षसैश्च महावीर्यैर्ऋक्षैश्चैव महाबलैः एवं तेषां ययौ मासो द्वितीयः शिशिरः सुखम् वानराणां प्रहृष्टानां राक्षसानां च सर्वशः इक्ष्वाकुनगरे रम्ये परां प्रीतिमुपासताम् रामस्य प्रीतिकरणैः कालस्तेषां सुखं ययौ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 39 सर्गः। अथ 40 सर्गः। तथा स्म तेषां वसता मृक्षवानररक्षसाम् राघवस्तु महातेजः सुग्रीवमिदमब्रवीत् गम्यतां सौम्य किष्किन्धां दुराधर्षां सुरासुरैः पालयस्व सामात्यै राज्यं निहतकण्टकम् अंगदं च महाबाहो प्रीत्या परमया युत पश्यत्वं हनुमन्तं च नलं च सुमहाबलम् शुषेणं स्वसुरं वीरं तारं च बलिनाम्बरं कुमुदं चैव दुर्धर्षं नीलं चैव महाबलम् वीरं शतबलिं चैव मैन्दं द्विविधमेव च गजं गवाक्षं गवयं शरभं च महाबलम् वृक्षराज चतुर्धर्षं जाम्बवन्तं महाबलम् पश्य प्रीतिसमायुक्तो गन्धमादनमेव च ऋषभं च सुविक्रान्तं प्लवगं च सुपाटलं केसरिं शरभं शुम्भं शङ्खचूडं महाबलम् ये ये मे सुमहात्मानो मदर्थे त्यक्तजीविताः पश्यत्वं प्रीतिसंयुक्तो मा चैषां विप्रियं कृताः एवमुक्त्वा च सुग्रीव माश्लिष्य च पुनः पुनः विभीषणमुवाचाथ रामो मधुरया गिरा लङ्कां प्रसादि धर्मेण धर्मज्ञस्त्वं मतो मम पुरस्य राक्षसानां च भ्रातुर्वैश्रवणस्य च मा च बुद्धिमधर्मे त्वं कुर्या राजन् कथञ्चन बुद्धिमन्तो हि राजानो ध्रुवमश्नन्ति मेदिनीम् अहं च नित्यशो राजन् सुग्रीवसहितस्त्वया स्मर्तव्यः परया प्रीत्या गच्छत्वं विगतज्वरः रामस्य भाषितं श्रुत्वा
ऋक्षवानरराक्षसाः साधु साध्विति काकुत्स्थं प्रशंसुः पुनः पुनः। तव बुद्धिर्महाबाहो वीर्यमद्भुतमेव च माधुर्यं परमं राम स्वयंभोरिव नित्यदा। तेषामेवं ब्रुवाणानां वानराणां च रक्षसां हनुमान् प्रणतो भूत्वा राघवं वाक्यमब्रवीत्। स्नेहो मे परमो राजन्स्त्वयि तिष्ठतु नित्यदा भक्तिश्च नियता वीर भावो नान्यत्र गच्छतु। यावद् रामकथा वीर चरिष्यति महीतले तावत् शरीरे वत्स्यन्तु प्राणा मम न संशयः। यच्चैतच्चरितं दिव्यं कथा ते रघुनन्दन तन्मयाप्सरसो राम श्रावयेयुर्नरर्षभ। तच्छ्रुत्वाहं ततो वीर तव चर्यामृतं प्रभो उत्कण्ठां तां हरिष्यामि मेघलेखामिवानिलः। एवं ब्रुवाणं रामस्तु हनुमन्तं वरासनात् उत्थाय सस्वजेष्णेयाद् वाक्यमेतदुवाचः। एवमेतत् कपिश्रेष्ठ भविता नात्र संशयः चरिष्यति कथा यावद् एषा लोके च मामिका। तावत्ते भविता कीर्ति शरीरेऽप्यसवस्तथा लोका हि यावत् स्थास्यन्ति तावत् स्थास्यन्ति मे कथाः। एकैकस्योपकारस्य प्राणान् दास्यामि ते कपे शेषस्योपकाराणां भवामऋणिनो वयम्। मदङ्गे जीर्णतां यातु यत्त्वयोपकृतं कपे नरः प्रत्युपकाराणाम् आपत्स्वायाति पात्रताम्। ततोऽस्य हारं चन्द्राभं मुच्यकण्ठात् स राघवः वैदूर्यतरलं कण्ठे बबन्ध च हनूमतः। तेनोरसि निबद्धेन हारेण महता कपिः रराज हेमशैलेन्द्रश्चन्द्रेणाक्रान्त मस्तकः। श्रुत्वा तु राघवस्यैतद् उत्थायोत्थाय वानराः प्रणम्य शिरसा पादौ निर्जग्मुस्ते महाबलाः। सुग्रीवः स च रामेण निरन्तरमुरोगतः विभीषणश्च धर्मात्मा सर्वे ते बाष्पविक्लवाः। सर्वे च ते बाष्पकलाः साश्रुनेत्रा विचेतसा सम्मूढा इव दुःखेन त्यजन्तो राघवं तदा। कृतप्रसादास्तेनैवं राघवेण महात्मना जग्मुः स्वं स्वं गृहं सर्वे देही देहमिव त्यजन्। ततस्तु ते राक्षसरिक्षवानराः प्रणम्य रामं रघुवंशवर्धनम् वियोगजाश्रुप्रतिपूर्णलोचनाः प्रतिप्रयातास्तु यथा निवासिनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 40 सर्गः। अथ 41 सर्गः। विसृज्य च महाबाहुर्ऋक्षवानरराक्षसान् भ्रातृभिः सहितो रामः प्रमुमोद सुखं सुखी।
अथापराह्न समये भ्रातृभिः सह राघव शुश्राव मधुरां वाणी मन्तरिक्षान् महाप्रभुः सौम्य राम निरीक्षस्व सौम्येन वदनेन मां कुबेर भवनात् प्राप्तं विद्धि मां पुष्पकं प्रभो तव शासनमाज्ञाय गतोऽस्मि भवनं प्रति उपस्थातुं नरश्रेष्ठ स च मां प्रत्यभाषत निर्जितस्त्वं नरेन्द्रेण राघवेण महात्मना निहत्य युधि दुर्धर्षं रावणं राक्षसेश्वरम् ममापि परमा प्रीतिर्हते तस्मिन् दुरात्मनि रावणे सगणे चैव सपुत्रे सह बान्धवे सत्वं रामेण लङ्कायां निर्जितः परमात्मना बह सौम्य त्वमेव त्वमहमाज्ञापयामि ते परमो ह्येष मे कामो यत्त्वं राघवनन्दनं बहिर्लोकस्य संयानं गच्छस्व विगतज्वरः सोऽहं शासनमाज्ञाय धनदस्य महात्मनः त्वत्सकाशमनुप्राप्तो निर्विशङ्कः प्रतीच्छ माम् अधृष्यः सर्वभूतानां सर्वेषां धनदाज्ञया चराम्यहं प्रभावेण तवाज्ञां परिपालयन् एवमुक्तस्तदा रामः पुष्पकेण महाबलः उवाच पुष्पकं दृष्ट्वा विमानं पुनरागतम् यद्येवं स्वागतं तेस्तु विमानवर पुष्पक आनुकूल्याद्धनेशस्य प्रिक्तदोषो न नो भवेत् लाजैश्चैव तथा पुष्पैर्धूपैश्चैव सुगन्धिभिः पूजयित्वा महाबाहु राघवः पुष्पकं तदा गम्यतामिति चोवाच आगच्छत्वं स्मरे यदा सिद्धानां च गतौ सौम्य मा विषादेन योजय प्रतिघातश्च ते मा भूत् यथेष्टं गच्छतो दिशः एवमस्त्विति रामेण पूजयित्वा विसर्जितम् अभिप्रेतां दिशं तस्मात् प्रायात् तत्पुष्पकं तदा एवमन्तर्हिते तस्मिन् पुष्पके सुकृतात्मनि भरतः प्राञ्जलिर्वाक्य मुवाच रघुनन्दनं विबुधात्मनि दृश्यन्ते त्वयि वीर प्रशासति अमानुषाणि सत्त्वानि व्याहृतानि मुहुर्मुहुः अनामयश्च मर्त्यानां साग्रो मासो गतो ह्ययम् जीर्णानामपि सत्त्वानां मृत्युर्नायाति राघव अरोगप्रसवा नार्यो वपुष्मन्तो हि मानवाः हर्षश्चाभ्यधिको राजन् जनस्य पुरवासिनः काले वर्षति पर्जन्यः पातयन्नमृतं पयः वाताश्चापि प्रभान्त्येते स्पर्शयुक्ताः सुखाः शिवाः ईदृशो नश्चिरं राजा भवेदिति नरेश्वरः कथयन्ति पुरे राजन् पौरजानपदास्तथा एतावाचः सुमधुरा भरतेन समीरिताः श्रुत्वा रामो मुदा युक्तो बभूव नृपसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे
एकचत्वारिंशः सर्गः। अथ द्विचत्वारिंशः सर्गः। स विसृज्य ततो रामः पुष्पकं हेमभूषितम् प्रविवेश महाबाहु रशोकवनिकां तदा चन्दना गुरुचूतैश्च तुङ्गकालेयकैरपि देवदारुवनैश्चापि समन्तादुपशोभिताम् चम्पका गुरुपुन्नाग मधुकपनसासनैः शोभितां पारिजातैश्च विधूमज्वलनप्रभैः लोध्रनीपार्जुनैर्नागैः सप्तपर्णातिमुक्तकैः मन्दारकदलीगुल्म लताजालसमावृताम् प्रियङ्गुभिः कदम्बैश्च तथा च बकुलैरपि जम्बूभिर्दाडिमैश्चैव कोविदारैश्च शोभिताम् सर्वदा कुसुमैरम्यैः फलवद्भिर्मनोरमैः दिव्यगन्धरसोपेतैस्तरुणाङ्कुरपल्लवैः तथैव तरुभिर्दिव्यैः शिल्पिभिः परिकल्पितैः चारुपल्लवपुष्पाढ्यैर्मत्तभ्रमरसङ्कुलैः कोकिलैर्भृङ्गराजैश्च नानावर्णैश्च पक्षिभिः शोभितां शतसश्चित्रां च्यूतवृक्षावतंसकैः शातकुम्भनिभाः केचिदग्निशिखोपमाः नीलाञ्जननिभाश्चान्ये भान्ति तत्र स्म पादपाः सुरभीणि च पुष्पाणि माल्यानि विविधानि च दीर्घिका विविधाकाराः पूर्णाः परमवारिणाः माणिक्यकृतसोपानाः स्फाटिकान्तरकुट्टिमाः फुल्लपद्मोत्पलवनाश्चक्रवाकोपशोभिताः दात्यूहशुकसङ्घुष्टा हंससारसनादिताः तरुभिः पुष्पशवलैस्तीरजैरुपशोभिताः प्राकारैर्विविधाकारैः शोभिताश्च शिलातलैः तत्रैव च वनोद्देशे वैदूर्यमणिसन्निभैः शाद्वलैः परमोपेताम् पुष्पितद्रुमकाननाम् तत्र सङ्घर्षजातानाम् वृक्षाणाम् पुष्पशालिनाम् प्रस्तराः पुष्पशबला नभस्तारागणैरिव नन्दनम् यथेन्द्रस्य ब्राह्मं चैत्ररथं यथा तथा भूतं हि रामस्य काननं सन्निवेशनं बहुवासनगृहोपेतां लतासनसमावृताम् अशोकवनिकां स्फीतां प्रविश्य रघुनन्दन आसने च शुभाकारे पुष्पप्रकरभूषिते कुशास्तरणसंस्तीर्णे रामः सन्निशशाद सीतामादाय हस्तेन मधुमैरेयकं शुचि पाययामास काकुत्स्थः शचीमिव पुरन्दर मांसानि च सुमृष्टानि फलानि विविधानि च रामस्याभ्यवहारार्थम् किङ्करास्तूर्णमाहरन् उपानृत्यंश्च राजानं नृत्यगीतविशारदाः अप्सरोरगसङ्घाश्च किन्नरी परिवारिताः दक्षिणारूपवत्यश्च स्त्रियः पानवशं गताः
उपानृत्यन्तकाकुत्स्थम् नृत्यगीतविशारदाः मनोभिरामा रामास्ता रामो रमयताम्बरः रमयामास धर्मात्मा नित्यं परमभूषितः स तया सीतया सार्ध मासीनो वीरराजः अरुन्धत्या इवासीनो वसिष्ठ इव तेजसा एवं रामो मुदा युक्तः सीतां सुरसुतोपमाम् रमयामास वैदेही महन्यहनि देववत् तथा तयोर्विहरतो सीता राघवयोश्चिरम् अत्यक्रामच्छुभः कालः शैशिरो भोगदः सदा 10 वर्षसहस्राणि गतानि सुमहात्मनोः प्राप्तयोर्विविधान् भोगान् अतीतः शिशिरागमः पूर्वाण्ये धर्मकार्याणि कृत्वा धर्मेण धर्मवित् शेषं दिवसभागार्ध मन्तःपुरगतो भवत् सीतापि देवकार्याणि कृत्वा पौर्वाण्यकानि वै श्वश्रूणामकरोत् पूजां सर्वासामविशेषतः अभ्यगच्छत्ततो रामं विचित्राभरणाम्बरा त्रिविष्टपे सहस्राक्ष मुपविष्टं यथा शची दृष्ट्वा तु राघवः पत्नीं कल्याणेन समन्वितां प्रहर्षमतुलं लेवे साधु साध्विति चाब्रवीत् अब्रवीच्च परारोहां सीतां सुरसुतोपमाम् अपत्यलाभो वैदेहि त्वय्ययं समुपस्थितः किमिच्छसि परारोहे कामः किं क्रियतां तव स्मितं कृत्वा तु वैदेहि रामं वाक्यमथा ब्रवीत् तपोवनानि पुण्यानि द्रष्टुमिच्छामि राघव गंगातीरोपविष्टानां ऋषीणाम् उग्रतेजसाम् फलमूलाशिनां देव पादमूलेषु वर्धितुम् एष मे परमः कामो यन्मूलफलभोजिनाम् अप्येकरात्रिं काकुत्स्थ निवसेयं तपोवने तथेति च प्रतिज्ञातम् रामेणाक्लिष्टकर्मणा विश्रब्धा भव वैदेहि श्वो गमिष्यस्य संशयम् एवमुक्त्वा तु काकुत्स्थो मैथिलीं जनकात्मजाम् मध्यकक्षान्तरं रामो निर्जगाम सुहृद्वृतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 42 सर्गः। अथ 43 सर्गः। तत्रोपविष्टं राजान मुपासन्ते विचक्षणाः कथानां बहुरूपाणां हास्यकाराः समन्ततः विजयो मधुमत्तश्च काश्यपो मङ्गलः कुलः सुराजिः कालियो भद्रो दन्तवक्त्रः सुमागधः एते कथा बहुविधाः परिहाससमन्विताः कथयन्ति स्म संहृष्टा राघवस्य महात्मनः। ततः कथायां कस्याञ्चित् राघवः समभाषत काः कथा नगरे भद्र वर्तन्ते विषयेषु च मामाश्रितानि कान्याहुः पौरजानपदा जनाः किं च सीतां समाश्रित्य
भरतं किं च लक्ष्मणम् किं नु शत्रुघ्नमुद्दिश्य कैकेयीं किं नु मातरम् वक्तव्यतां च राजानो वने राज्ये व्रजन्ति च। एवमुक्ते तु रामेण भद्रः प्राञ्जलिरब्रवीत् स्थिताः शुभाः कथा राजन् वर्तन्ते पुरवासिनाम् अमुं तु विजयं सौम्य दशग्रीववधार्जितं भूयिष्ठं स्वपुरे पौरैः कथ्यन्ते पुरुषर्षभ। एवमुक्तस्तु भद्रेण राघवो वाक्यमब्रवीत् कथयस्व यथा तत्त्वं सर्वं निरवशेषतः शुभाशुभानि वाक्यानि कान्याहुः पुरवासिनः श्रुत्वेदानीं शुभं कुर्याम् न कुर्यामशुभानि च। कथयस्व च विश्रब्धो निर्भयं विगतज्वरः कथयन्ति यथा पौराः पापा जनपदेषु च। राघवेणैव मुक्तस्तु भद्रः सुरुचिरं वचः प्रत्युवाच महाबाहुं प्राञ्जलिः सुसमाहितः शृणु राजन् यथा पौराः कथयन्ति शुभाशुभम् चत्वरापणरथ्यासु वनेषूपवनेषु च दुष्करं कृतवान् रामः समुद्रे सेतुबन्धनम् अश्रुतं पूर्वकैः कैश्चित् देवैरपि सदानवैः रावणश्च दुराधर्षो हतः सबलवाहनः वानराश्च वशं नीता रिक्षाश्च सह राक्षसैः हत्वा च रावणं संघे सीतामाहृत्य राघवः अमर्षं पृष्ठतः कृत्वा स्ववेश्म पुनरानयत् कीदृशं हृदये तस्य सीता संभोगजं सुखम् अङ्कमारोप्य तु पुरा रावणेन बलाद्धृताम् लङ्कामपि पुरा नीता मशोकवनिकां गताम् रक्षसां वशमापन्ना कथं रामो न कुत्स्यते अस्माकमपि दारेषु सहनीयं भविष्यति यथा हि कुरुते राजा प्रजास्तमनुवर्तते एवं बहुविधा वाचो वदन्ति पुरवासिनः नगरेषु च सर्वेषु राजन् जनपदेषु च तस्यैवं भाषितं श्रुत्वा राघवः परमार्थवत् उवाच सुहृदः सर्वान् कथमेतद्वदन्तु माम् सर्वे तु शिरसा भूमा बभिवाद्य प्रणम्य च प्रत्यूचो राघवं दीन मेवमेतन्न संशयः श्रुत्वा तु वाक्यं काकुत्स्थः सर्वेषां समुदीरितं विसर्जयामास तदा वयस्यान् शत्रुसूदनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 43 सर्गः। अथ 44 सर्गः। विसृज्य तु सुहृद्वर्गं बुद्ध्या निश्चित्य राघवः समीपे द्वास्थमासेन मिदं वचनमब्रवीत् शीघ्रमानय सौमित्रिं लक्ष्मणं शुभलक्षणं
भरतं च महाभागं शत्रुघ्नमपराजितम् रामस्य वचनं श्रुत्वा द्वास्थो मूर्ध्नि कृताञ्जलिः लक्ष्मणस्य गृहं गत्वा प्रविवेशानिवारितः उवाच सुमहात्मानं वर्धयित्वा कृताञ्जलिः द्रष्टुमिच्छति राजा त्वां गम्यतां तत्र माचिरम् बाढमित्येव सौमित्रिः कृत्वा राघवशासनं प्राद्रवद् रथमारुह्य राघवस्य निवेशनम् प्रयान्तं लक्ष्मणं दृष्ट्वा द्वास्थो भरतमन्तिकात् उवाच भरतं तत्र वर्धयित्वा कृताञ्जलिः विनयावनतो भूत्वा राजा त्वां द्रष्टुमिच्छति भरतस्तु वच श्रुत्वा द्वास्थाद् रामसमीरितम् उत्पपातासनात् तूर्णं पद्भ्यामेव महाबलः दृष्ट्वा प्रयान्तं भरतं त्वरमाणः कृताञ्जलिः शत्रुघ्न भवनं गत्वा ततो वाक्यमुवाच एह्यागच्छ रघुश्रेष्ठ राजा त्वां द्रष्टुमिच्छति गतो हि लक्ष्मणः पूर्वं भरतश्च महायशाः श्रुत्वा तु वचनं तस्य शत्रुघ्नः परमासनात् शिरसा वन्द्य धरणीं प्रययौ यत्र राघवः द्वास्थस्त्वागम्य रामाय सर्वानेव कृताञ्जलिः निवेदयामास तथा भ्रातॄन् स्वान् समुपस्थितान् कुमारानागतान् श्रुत्वा चिन्ताव्याकुलितेन्द्रियः अवाङ्मुखो दीनमना द्वास्थं वचनमब्रवीत् प्रवेशय कुमारांस्त्वं मत्समीपं त्वरान्वितः एतेषु जीवितं मय्य मेते प्राणाः प्रिया मम आज्ञप्तास्तु नरेन्द्रेण कुमाराः शुक्लवाससः प्रौवाह प्राञ्जलयो भूत्वा बिभिषुस्ते समाहिताः ते तु दृष्ट्वा मुखं तस्य सग्रहं शशिनं यथा सन्ध्यागतमिवादित्यं प्रभया परिवर्जितं बाष्पपूर्णे च नयने दृष्ट्वा रामस्य धीमतः हतशोभं यथा पद्मं मुखं वीक्ष्य च तस्य ते ततोऽभिवाद्य त्वरिताः पादौ रामस्य मूर्धभिः तस्थुः समाहिताः सर्वे रामस्त्वश्रूण्यवर्तयत् तान् परिष्वज्य बाहुभ्यामुत्थाप्य च महाबलः आसनेश्वासतेत्युक्त्वा ततो वाक्यं जगादः भवन्तो मम सर्वस्वं भवन्तो जीवितं मम भवद्भिश्च कृतं राज्यं पालयामि नरेश्वराः भवन्तः कृतशास्त्रार्था बुद्ध्या च परिनिष्ठिताः सम्भूय च मदर्थोय मन्वेष्टव्यो नरेश्वराः यथा वदति काकुत्स्थे अवधानपरायणाः उद्विग्नमनसः सर्वे किं नु राजाभिधास्यति इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये
उत्तरकाण्डे चतुश्चत्वारिंशः सर्गः। अथ पञ्चचत्वारिंशः सर्गः। तेषां समुपविष्टानां सर्वेषां दीनचेतसाम् उवाच वाक्यं काकुत्स्थो मुखेन परिशुष्यत। सर्वे शृणुत भद्रं वो मा कुरुध्वं मनोऽन्यथा। पौराणां मम सीतायां यादृशी वर्तते कथा। पौरापवादः सुमहांस्तथा जनपदस्य च वर्तते मयि विभत्सा सा मे मर्माणि कृन्तति। अहं किल कुले जात इक्ष्वाकूणां महात्मनां सीतापि सत्कुले जाता जनकानां महात्मनाम्। जानासि त्वं यथा सौम्य दण्डके विजने वने रावणेन हिता सीता स च विध्वंसितो मया। तत्र मे बुद्धिरुत्पन्ना जनकस्य सुतां प्रति अत्रोषितामिमां सीता मानयेयं कथं पुरीम्। प्रत्ययार्थं ततः सीता विवेश ज्वलनं तदा प्रत्यक्षं तव सौमित्रे देवानां हव्यवाहनः। अपापां मैथिलीमाह वायुश्चाकाशगोचरः चन्द्रादित्यौ च संशेते सुराणां सन्निधौ पुरा। ऋषीणां चैव सर्वेषामपापां जनकात्मजाम् एवं शुद्ध समाचारा देवगन्धर्वसन्निधौ। लङ्काद्वीपे महेन्द्रेण मम हस्ते निवेशिता अन्तरात्मा च मे वेत्ति सीतां शुद्धां यशस्विनीम्। ततो गृहीत्वा वैदेही मयोध्यामहमागतः अयं तु मे महान् बाधः शोकश्च हृदि वर्तते। पौरापवादः सुमहांस्तथा जनपदस्य च अकीर्तिर्यस्य गीयेत लोके भूतस्य कस्यचित्। पतत्येवाधमान् लोकान् यावच्छब्दः प्रकीर्त्यते अकीर्तिर्निन्द्यते देवैः कीर्तिर्लोकेषु पूज्यते। कीर्त्यर्थं तु समारम्भः सर्वेषां सुमहात्मनाम् अप्यहं जीवितं जय्याम् युष्मान् वा पुरुषर्षभाः। अपवादभयाद् भीतः किं पुनर्जनकात्मजाम् तस्माद् भवन्तः पश्यन्तु पतितं शोकसागरे। न हि पश्याम्यहं भूतं किञ्चित् दुःखमतोऽधिकम् श्वस्त्वं प्रभाते सौमित्रे सुमन्त्राधिष्ठितं रथम् आरुह्य सीतामारोप्य विषयान्ते समुत्सृज गङ्गायास्तु परे पारे वाल्मीकेस्तु महात्मनः। आश्रमो दिव्यसङ्काश स्तमसातीरमाश्रितः तत्रैतां विजने देशे विसृज्य रघुनन्दन। शीघ्रमागच्छ सौमित्रे कुरुष्व वचनं मम न चास्मि प्रतिवक्तव्यः सीतां प्रति कथञ्चन। तस्मात् त्वं गच्छ सौमित्रे नात्र कार्या विचारणा
अप्रीतिर्हि परा मह्यं त्वयैतत् प्रतिवारिते शापिता हि मया यूयं पादाभ्यां जीवितेन च ये मां वाक्यान्तरे ब्रूयुरनुनेतुं कथञ्चन अहिता नाम ते नित्यं मदभीष्टविघातनात् मानयन्तु भवन्तो मां यदि मच्छासने स्थिताः इतोऽद्यनीयतां सीता कुरुष्व वचनं मम पूर्वमुक्तोऽहमनया गङ्गातीरेऽहमाश्रमान् पश्येयमिति तस्याश्च कामः संवर्ततामयम् एवमुक्त्वा तु काकुत्स्थो बाष्पेण पिहिते क्षणः संविवेश सधर्मात्मा भ्रातृभिः परिवारितः शोकसंविघ्न हृदयो निशश्वास यथा द्वीपः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे पञ्चचत्वारिंशः सर्गः। अथ षट्चत्वारिंशः सर्गः। ततो रजन्यां व्युष्टायां लक्ष्मणो दीनचेतनः सुमन्त्रमब्रवीद्वाक्यं मुखेन परिशुष्यत सारथे तुरगान् शीघ्रान् योजयस्व रथोत्तमे स्वास्तीर्णं राजवचनात् सीतायाश्चाशनं शुभम् सीता हि राजवचनाद् आश्रमं पुण्यकर्मणां मया नेया महर्षीणां शीघ्रमानीयतां रथः सुमन्त्रस्तु तथेत्युक्त्वा युक्तं परमबाजिभिः रथं सुरुचिरप्रख्यं स्वास्तीर्णं सुखशय्यया आनीयोवाच सौमित्रिं मित्राणां मानवर्धनं रथोऽयं समनुप्राप्तो यत्कार्यं क्रियतां प्रभो एवमुक्तः सुमन्त्रेण राजभीष्मणि लक्ष्मणः प्रविश्य सीतामासाद्य व्याजहार नरर्षभः त्वया किलैष नृपतिर्वरं वै याचितः प्रभु नृपेण च प्रतिज्ञात माज्ञप्तश्चाश्रमं प्रति गङ्गातीरे मया देवी ऋषीणामाश्रमान् शुभान् शीघ्रं गत्वा तु वैदेहि शासनात् पार्थिवस्य नः अरण्ये मुनिभिर्जुष्टे अवनेया भविष्यसि एवमुक्ता तु वैदेहि लक्ष्मणेन महात्मना प्रहर्षमतुलं लेभे गमनं चाप्यरोचयत् वासांसि च महार्हाणि रत्नानि विविधानि च गृहीत्वा तानि वैदेही गमनायोपचक्रमे इमानि मुनिपत्नीनां दास्याम्याभरणान्यहम् वस्त्राणि च महार्हाणि धनानि विविधानि च सौमित्रिस्तु तथेत्युक्त्वा रथमारोप्य मैथिलीम् प्रययौ शीघ्रतुरगं रामस्याज्ञामनुस्मरन् अब्रवीच्च तदा सीता लक्ष्मणं लक्ष्मीवर्धनम् अशुभानि बहून्येव पश्यामि रघुनन्दन
नयनं मे स्फुरत्यद्य गात्रोत्कम्पश्च जायते हृदयं चैव सौमित्रे अस्वस्थमिव लक्षये औत्सुक्यं परमं चापि अधृतिश्च परा मम शून्यामेव च पश्यामि पृथिवीं पृथुलोचन अपि स्वस्ति भवेत् तस्य भ्रातुस्ते भ्रातृवत्सल श्वश्रूणां चैव मे वीर सर्वासामविशेषतः पुरे जनपदे चैव कुशलं प्राणिनामपि इत्यञ्जलिकृता सीता देवतामभ्ययाचत लक्ष्मणोऽर्थं ततः श्रुत्वा शिरसा वन्द्य मैथिलीम् शिवमित्यब्रवीत् धृष्टो हृदयेन विशुष्यत ततो वासमुपागम्य गोमती तीर आश्रमे प्रभाते पुनरुत्थाय सौमित्रिः सूतमब्रवीत् योजयस्व रथं शीघ्र मध्य भागीरथी जलम् शिरसा धारयिष्यामि त्र्यम्बक इवौजसा सोऽश्वान् विचारयित्वा तु रथे युक्तान् मनोजवान् आरोहस्वेति वैदेहीं सूतः प्राञ्जलिरब्रवीत् सा तु सूतस्य वचनादारुरोह रथोत्तमम् सीता सौमित्रिणा सार्धं सुमन्त्रेण च धीमता आससाद विशालाक्षी गंगां पापविनाशिनीम् अथार्धदिवसे गत्वा भागीरथ्या जलाशयम् निरीक्ष्य लक्ष्मणो दीनः प्ररुरोद महास्वनः सीता तु परमायत्ता दृष्ट्वा लक्ष्मणमातुरम् उवाच वाक्यं धर्मज्ञा किमिदं रुद्यते त्वया जाह्नवी तीरमासाद्य चिराभिलषितं मम हर्षकाले किमर्थं मां विषादयसि लक्ष्मण नित्यं त्वं राम पार्श्वेषु वर्तसे पुरुषर्षव कच्चिद् विना कृतस्तेन द्विरात्रं शोकमागतः ममापि दयितो रामो जीवितादपि लक्ष्मण न चाहमेवं शोचामि मयिवं त्वं बालिशो भव तारयस्व च मां गंगां दर्शयस्व च तापसान् ततो मुनिभ्यो वासांसि दास्याम्याभरणानि च ततः कृत्वा महर्षीणां यथार्हमभिवादनम् तत्र चैकां निशामुष्य यास्यामस्तां पुरीं पुनः ममापि पद्मपत्राक्षं सिंहोरस्कं कृशोदरं त्वरते हि मनो द्रष्टुं रामं रमयताम्बरम् तस्यास्तद्वचनं श्रुत्वा प्रमृज्य नयने शुभे नाविकानाह्वयामास लक्ष्मणः परवीरः इयं ससज्जा नौश्चेति दाशाः प्राञ्जलयो ब्रुवन् तितीर्षुर्लक्ष्मणो गंगां शुभां नावमुपारुहत् गंगां सन्तारयामास
लक्ष्मणस्तां समाहितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे षट्चत्वारिंशः सर्गः। अथ सप्तचत्वारिंशः सर्गः। अथ नावं सुविस्तीर्णां नैषादीं राघवानुजः आरुरोह समायुक्तां पूर्वमारोप्य मैथिलीम् सुमन्त्रं चैव सरथं स्थीयतामिति लक्ष्मणः उवाच शोकसन्तप्तः प्रयाहीति च नाविकम्। ततस्तीरमुपागम्य भागीरथ्याः स लक्ष्मणः उवाच मैथिलीं वाक्यं प्राञ्जलिर्बाष्पसंवृतः। हृद्गतं मे महच्छल्यं यस्मादार्येण धीमता अस्मिन्निमित्ते वैदेहि लोकस्य वचनीकृतः। श्रेयो हि मरणं मेद्य मृत्युर्वा यत्परं भवेत् न चास्मिन्नीदृशे कार्ये नियोज्यो लोकनिन्दिते। प्रसीद च न मे पापं कर्तुमर्हसि शोभने इत्यञ्जलिकृतो भूमौ निपपात स लक्ष्मणः। रुदन्तं प्राञ्जलिं दृष्ट्वा काङ्क्षन्तं मृत्युमात्मनः मैथिली भृशसंविघ्ना लक्ष्मणं वाक्यमब्रवीत्। किमिदं नावगच्छामि ब्रूहि तत्त्वेन लक्ष्मण पश्यामि त्वां न च स्वस्थमपि क्षेमं महीपतेः। शापितोऽसि नरेन्द्रेण यत्त्वं सन्तापमागतः तद्ब्रूयाः सन्निधौ मय्य महमाज्ञापयामि ते। वैदेह्या चोद्यमानस्तु लक्ष्मणो दीनचेतनः अवाङ्मुखो बाष्पगलो वाक्यमेतदुवाचः। श्रुत्वा परिषदो मध्ये ह्यपवादं सुदारुणं पुरे जनपदे चैव त्वत्कृते जनकात्मजे। रामः सन्तप्तहृदयो मां निवेद्य गृहं गतः न तानि वचनीयानि मया देवि तवाग्रतः। यानि राज्ञा हृदि न्यस्तान्यमर्षात् पृष्ठतः कृतः सा त्वं त्यक्ता नृपतिना निर्दोषा मम सन्निधौ। पौरापवादभीतेन ग्राह्यं देवि न तेऽन्यथा आश्रमान्तेषु च मया त्यक्तव्या त्वं भविष्यसि। राज्ञः शासनमादाय तथैव किल दौर्हृदम् तदेतज्जाह्नवीतीरे ब्रह्मर्षीणां तपोवनम्। पुण्यं च रमणीयं च मा विषादं कृथाः शुभे राज्ञो दशरथस्यैव पितुर्मे मुनिपुङ्गवः। सखा परमको विप्रो वाल्मीकिः सुमहायशाः पादच्छायामुपागम्य सुखमस्य महात्मनः। उपवासपरैकाग्रा वसत्वं जनकात्मजे पतिव्रता त्वमास्थाय रामं कृत्वा सदा हृदि श्रेयस्ते परमं देवि तथा कृत्वा भविष्यति।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 47 सर्गः। अथ 48 सर्गः। लक्ष्मणस्य वच श्रुत्वा दारुणं जनकात्मजा परं विषादमागम्य वैदेही निपपातः। सा मुहूर्तमिवासंज्ञा बाष्पपर्याकुलेक्षणा लक्ष्मणं दीनया वाचा उवाच जनकात्मजा मामिकेयं तनुर्नूनं सृष्टा दुःखाय लक्ष्मण धात्रा यस्यास्तथा मेद्य दुःखमूर्तिः प्रदृश्यते। किं नु पापं कृतं पूर्वं को वा दारैर्वियोजितः याहं शुद्ध समाचारा त्यक्ता नृपतिना सती। पुराहमाश्रमे वासं रामपादानुवर्तिनी अनुरुध्यापि सौमित्रे दुःखे च परिवर्तिनी। सा कथं ह्याश्रमे सौम्य वत्स्यामि विजनीकृता आख्यास्यामि च कस्याहं दुःखं दुःखपरायणा। किं नु वक्ष्यामि मुनिषु कर्म च सत्कृतं प्रभो कस्मिन् वा कारणे त्यक्ता राघवेण महात्मना। न खल्वद्यैव सौमित्रे जीवितं जाह्नवीजले त्यजेयं राजवंशस्तु भर्तुर्मे परिहास्यते। यथाज्ञं कुरु सौमित्रे त्यज्य मां दुःखभागिनीं निदेशे स्थीयतां राज्ञः शृणु चेदं वचो मम। श्वश्रूणामविशेषेण प्राञ्जलिप्रग्रहेण च शिरसा वन्द्य चरणौ कुशलं ब्रूहि पार्थिवम्। शिरसा विनतो ब्रूयाः सर्वासामेव लक्ष्मण वक्तव्यश्चापि नृपति धर्मेषु सुसमाहितः। जानासि च यथा शुद्धा सीता तत्त्वेन राघव भक्त्या च परया युक्ता हिता च तव नित्यशः। अहं त्यक्ता च ते वीर अयशोभिरुणा जने यच्च ते वचनीयं स्यादपवादः समुत्थितः। मया च परिहर्तव्यं त्वं हि मे परमागतिः वक्तव्यश्चैव नृपति धर्मेण सुसमाहितः। यथा भ्रातृषु वर्तेथा तथा पौरेषु नित्यदा परमो ह्येष धर्मस्ते तस्मात् कीर्तिरनुत्तमा। यत्तु पौरजने राजन् धर्मेण समवाप्नुयात् अहं तु नानुशोचामि स्वशरीरं नरर्षभ। यथापवादं पौराणां तथैव रघुनन्दन पतिर्हि देवता नार्याः पतिर्बन्धुः पतिर्गुरुः। प्राणैरपि प्रियं तस्मात् भर्तुः कार्यं विशेषतः इति मद्वचनाद् रामो वक्तव्यो मम संग्रहः। निरीक्ष्यमाद्य गच्छत्व मृतुकालातिवर्तिनीम् एवं ब्रुवन्त्यां सीतायां
लक्ष्मणो दीनचेतनः शिरसा वन्द्य धरणीं व्याहर्तुं न शशाकः प्रदक्षिणं च तां कृत्वा रुदन्नेव महास्वनः ध्यात्वा मुहूर्तं तामाह किं मां वक्ष्यसि शोभने दृष्टपूर्वं न ते रूपं पादौ दृष्टौ तवानघे कथमत्र हि पश्यामि रामेण रहितां वने इत्युक्त्वा तां नमस्कृत्य पुनर्नावमुपारुहत् आरुरोह पुनर्नावं नाविकं चाभ्यचोदयत् स गत्वा चोत्तरं तीरं शोकभारसमन्वितः सम्मूढ इव दुःखेन रथमध्यारुहद्रुतं मुहुर्मुहुः परावृत्य दृष्ट्वा सीतामनाथवत् चेष्टन्तीं परतीरस्थां लक्ष्मणः प्रययावथ दूरस्थं रथमालोक्य लक्ष्मणं च मुहुर्मुहुः निरीक्ष्यमाणां तूद्विग्नां सीतां शोकः समाविशत् सा दुःखभारावनता यशस्विनी यशोधरा नाथमपश्यति सती रुरोदसा बर्हिणनादिते वने महास्वनं दुःखपरायणा सती। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 48 सर्गः। अथ 49 सर्गः। सीतां तु रुदतीं दृष्ट्वा ते तत्र मुनिदारकाः प्राद्रवन् यत्र भगवानास्ते वाल्मीकि रुग्रधीः अभिवाद्य मुनेः पादौ मुनिपुत्रा महर्षये सर्वे निवेदयामासुस्तस्यास्तु रुदितस्वनम् अदृष्टपूर्वा भगवन् कस्याप्येषा महात्मनः पत्नी श्रीरिव सम्मोहाद् विरौति विकृतानना भगवन् साधु पश्येस्त्वं देवतामिव खाच्युताम् नद्यास्तु तीरे भगवन् वरस्त्री कापि दुःखिता दृष्टास्माभिः प्ररुदिता दृढं शोकपरायणा अनर्हा दुःखशोकाभ्या मेका दीना अनाथवत् नो येनां मानुषीं विद्मः सत्क्रियास्याः प्रयुज्यताम् आश्रमस्याभिदूरे च त्वामियं शरणं गता त्रातारमिच्छते साध्वी भगवन् स्त्रातुमर्हसि तेषां तु वचनं श्रुत्वा बुद्ध्या निश्चित्य धर्मवित् तपसा लब्धचक्षुष्मान् प्राद्रवति यत्र मैथिली तं प्रयान्तमभिप्रेत्य शिष्यायेनं महामतिम् तं तु देशमभिप्रेत्य किञ्चित् पद्भ्यां महामतिः अर्घ्यमादाय रुचिरं जाह्नवीतीरमागमत् ददर्श राघवस्येष्टां सीतां पत्नीमनाथवत्
तां सीतां शोकभारार्तां वाल्मीकिर्मुनिपुङ्गवः उवाच मधुरां वाणीं लादयन्निव तेजसा। स्नुषा दशरथस्य त्वं रामस्य महिषी प्रिया जनकस्य सुता राज्ञः स्वागतं ते पतिव्रते। आयान्ति चासि विज्ञाता मया धर्म समाधिना कारणं चैव सर्वं मे हृदयेनोपलक्षितम्। तदचैव महाभागे विदितं मम तत्त्वतः सर्वं च विदितं मह्यं त्रैलोक्ये यद्धि वर्तते। अपापां वेद्मि सीतेते तपोलब्धेन चक्षुषा विश्रब्धा भव वैदेहि साम्प्रतं मयि वर्तसे। आश्रमस्या विदूरे मे तापस्यस्तपसि स्थिताः तास्त्वां वत्से यथा वत्सं पालयिष्यन्ति नित्यशः। इदमर्घ्यं प्रतीच्छत्वं विश्रब्धा विगतज्वरा यथा स्वगृहमभ्येत्य विषादं चैव मा कृताः। श्रुत्वा तु भाषितं सीता मुनेः परममद्भुतं शिरसा वन्द्य चरणौ तथेत्याह कृताञ्जलिः। तं प्रयान्तं मुनिं सीता प्राञ्जलिः पृष्ठतोऽन्वगात्। तं दृष्ट्वा मुनिमायान्तं वैदेह्या मुनिपत्नयः उपाजग्मुर्मुदा युक्ता वचनं चेदमब्रुवन्। स्वागतं ते मुनिश्रेष्ठ चिरस्यागमनं च ते अभिवादयामस्त्वां सर्वा उच्यतां किं च कुर्महे। तासां तद्वचनं श्रुत्वा वाल्मीकिरिदमब्रवीत् सीतेयं समनुप्राप्ता पत्नी रामस्य धीमतः। स्नुषा दशरथस्यैषा जनकस्य सुता सती अपापा पतिना त्यक्ता परिपाल्या मया सदा। इमां भवत्यः पश्यन्तु स्नेहेन परमेण हि गौरवान् मम वाक्याच्च पूज्यावोऽस्तु विशेषतः। मुहुर्मुहुश्च वैदेहीं परिधाय महायशाः स्वमाश्रमं शिष्यवृतः पुनरायान् महातपाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 49 सर्गः। अथ 50 सर्गः। दृष्ट्वा तु मैथिलीं सीता माश्रमे सम्प्रवेशिताम् सन्तापमगमद्घोरं लक्ष्मणो दीनचेतनः। अब्रवीच्च महातेजः सुमन्त्रं मन्त्रसारथिं सीता सन्तापजं दुःखं पश्य रामस्य सारथे। ततो दुःखतरं किं नु राघवस्य भविष्यति पत्नीं शुद्धसमाचारां विसृज्य जनकात्मजाम्। व्यक्तं दैवादहं मन्ये राघवस्य विना भवम् वैदेह्या सारथे नित्यं दैवं हि दुरतिक्रमम्। यो हि देवान् स गन्धर्वान् असुरान् सह राक्षसैः निहन्याद् राघवः क्रुद्धः स दैवं पर्युपासते। पुरा रामः पितुर्वाक्यात्
दण्डके विजने वने उषित्वा नववर्षाणि पञ्च चैव महावने ततो दुःखतरं भूयः सीताया विप्रवासनम् पौराणां वचनं श्रुत्वा नृशंसं प्रतिभाति मे को नु धर्माश्रयः सूत कर्मण्यस्मिन् यशो हरे मैथिलीं समनुप्राप्तः पौरैर्हीनार्थवादिभिः एतावाचो बहुविधाः श्रुत्वा लक्ष्मण भाषिताः सुमन्त्रः श्रद्धया प्राज्ञो वाक्यमेतदुवाचः न सन्तापस्त्वया कार्यः सौमित्रे मैथिलीं प्रति दृष्टमेतत्पुरा विप्रैः पितुस्ते लक्ष्मणाग्रतः भविष्यति दृढं रामो दुःखप्रायो विसौख्यभाक् प्राप्स्यते च महाबाहुर्विप्रयोगं प्रियैर्द्रुतम् त्वां चैव मैथिलीं चैव शत्रुघ्न भरतौ तथा स त्यजिष्यति धर्मात्मा कालेन महता महान् इदं त्वयि न वक्तव्यं सौमित्रे भरतेऽपि वा राज्ञा वो व्याहृतं वाक्यं दुर्वासा यदुवाचः महाजनसमीपे च मम चैव नरर्षभ ऋषिणा व्याहृतं वाक्यं वसिष्ठस्य च सन्निधौ ऋषेस्तु वचनं श्रुत्वा मामाह पुरुषर्षभ सूतं न क्वचिदेवं ते वक्तव्यं जनसन्निधौ तस्याहं लोकपालस्य वाक्यं तत्सु समाहितः नैव जात्वनृतं कुर्यामिति मे सौम्य दर्शनम् सर्वथैव न वक्तव्यं मया सौम्य तवाग्रतः यदि ते श्रवणे श्रद्धा श्रूयतां रघुनन्दन यद्यप्यहं नरेन्द्रेण रहस्यं श्रावितं पुरा तथाप्युदाहरिष्यामि दैवं हि दुरतिक्रमम् येनेदमीदृशं प्राप्तं दुःखं शोकसमन्वितं न त्वया भरतस्याग्रे शत्रुघ्नस्यापि सन्निधौ तच्छ्रुत्वा भाषितं तस्य गम्भीरार्थपदं महत् तथ्यं ब्रूहीति सौमित्रिः सूतं तं वाक्यमब्रवीत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 50 सर्गः। अथ 51 सर्गः। तथा संचोदितः सूतो लक्ष्मणेन महात्मना तद्वाक्यमृषिणा प्रोक्तं व्याहर्तुमुपचक्रमे पुराणाम्ना हि दुर्वासा अत्रेः पुत्रो महामुनि वसिष्ठस्याश्रमे पुण्ये वार्षिक्यं समुवासः तमाश्रमं महातेजाः पिता ते सुमहायशाः पुरोहितं महात्मानं दिदृक्षुरगमत् स्वयम् स दृष्ट्वा सूर्यसङ्काशं ज्वलन्तमिव तेजसा उपविष्टं वसिष्ठस्य सव्यपार्श्वे महामुनिम् तौ मुनीतापसश्रेष्ठौ विनीतो ह्यभ्यवादयत्
सताभ्यां पूजितो राजा स्वागतेनासनेन च पाद्येन फलमूलैश्च उवास मुनिभिः सह तेषां तत्रोपविष्टानां तास्ताः सुमधुराः कथाः बभूवुः परमर्षीणां मध्यादित्यगते हनि ततः कथायां कस्याञ्चित् प्राञ्जलिः प्रग्रहो नृपः उवाच तं महात्मान मत्रेः पुत्रं तपोधनं भगवन् किं प्रमाणेन मम वंशो भविष्यति किमायुश्च हि मे रामः पुत्राश्चान्ये किमायुष रामस्य ससुता ये स्युस्तेषामायुः कियत् भवेत् काम्यया भगवन् ब्रूहि वंशस्यास्य गतिं मम तच्छ्रुत्वा व्याहृतं वाक्यं राज्ञो दशरथस्य तु दुर्वासाः सुमहातेजा व्याहर्तुमुपचक्रमे शृणुराजन् पुरा वृत्तं तदा देवासुरे युधि दैत्याः सुरैर्भर्त्स्यमाना भृगुपत्नीं समाश्रिताः तया दत्ताभयास्तत्र न्यवसन्नभयास्तदा तया परिगृहीतांस्तान् दृष्ट्वा क्रुद्धः शुरेश्वरः चक्रेण शितधारेण भृगुपत्न्याः शिरोहरत् ततस्तां निहतां दृष्ट्वा पत्नीं भृगुकुलोद्भवः शशाप सहसा क्रुद्धो विष्णुं रिपुकुलार्दनम् यस्मादवध्यां मे पत्नी मवधीः क्रोधमूर्छितः तस्मात् त्वं मानुषे लोके जनिष्यसि जनार्दन तत्र पत्नी वियोगं त्वं प्राप्स्यसे बहुवार्षिकम् शापाभिहत चेतास्तु स्वात्मना भावितो भवतु अर्चयामास तं देवं भृगुः शापेन पीडितः तपसाराधितो देवो यब्रवीद् भक्तवत्सलः लोकानां सम्प्रियार्थं तु तं शापं गृह्य मुक्तवान् इह शप्तो महातेजा भृगुणा पूर्वजन्मनि इहागतो हि पुत्रत्वं तव पार्थिव सत्तमा राम इत्यभिविख्यातस्त्रिषु लोकेषु मानद तत्फलं प्राप्स्यते चापि भृगुशापकृतं महत् अयोध्यायाः पति रामो दीर्घकालं भविष्यति सुखिनश्च समृद्धाश्च भविष्यन्त्यस्य येनुगाः दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति समृद्धैश्चाश्वमेधैश्च इष्ट्वा परमदुर्जयः राजवंशांश्च बहुशो बहून् संस्थापयिष्यति द्वौ पुत्रौ तु भविष्येते सीतायां राघवस्य तु स सर्वमखिलं राज्ञो वंशस्याः गतागतम् आख्याय सुमहातेजास्तूष्णी मासीन्महामुनिः तूष्णीं भूते तदा तस्मिन् राजा दशरथो मुनौ अभिवाद्य महात्मानौ पुनरायात् पुरोत्तमम् एतद्वचो मया तत्र
मुनिना व्याहृतं पुरा श्रुतं हृदि च निक्षिप्तं नान्यथा तद्भविष्यति। सीतायाश्च ततः पुत्रा बभिषेक्ष्यति राघवः अन्यत्र न त्वयोध्यायां मुनेस्तु वचनं यथा। एवं गतेन संतापं कर्तुमर्हसि राघव सीतार्थे राघवार्थे वा दृढो भव नरोत्तम। श्रुत्वा तु व्याहृतं वाक्यं सूतस्य परमाद्भुतं प्रहर्षमतुलं लेवे साधु साध्विति चाब्रवीत्। ततः संवदतो रेवं सूतलक्ष्मणयोः पथि हस्तमर्के गते वासं केशिन्यां तावथोषतुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 51 सर्गः।